जय सदा शिवसमारम्भा आचार्यमध्यमाम् वन्दे गुरुपरम्पराम् श्रुतिस्मृति पुराणानाम् आलयं करुणालयं नमामि लोकशङ्करम् अपारि करुणासिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखर गुरुं प्रणमामि मुदान्वहम् श्री रामोदंत हेलो फ्री कान्फ्रेन्स काल ஸோ நிறைய பேருக்கு தெரியல எதில் வரணும் ஃப்ரீ கான்ஃபரன்ஸ் கால். ஸோ இவ 2 பேரும் ஜாயின் பண்ணிடுவா. நான் ஆரம்பிச்சுடுறேன். அகஜானன பத்மாக்கம் கஜானனம் மஹர்நிஷம் அநேகதம் சம்பக்தானாம் ஏகதந்தம் உபாஸ்மயே சரஸ்வதி நமஸ்துभ्यं வரதே காமரூபிணே வித்யாரம்பம் கரிஷ்யாமி सिद्धिर्भवतु मे सदा. श्रीरामोदन्तम् अथ बालकाण्डः श्रीपतिं प्रणिपत्याहं श्रीवत्साङ्कितवक्षसं श्रीरामोदन्तम् आख्यासे श्रीवाल्मीकि प्रकीर्तितम्. नेक्स्ट कृष्ण सर. சுபாஷினி படிமா நெக்ஸ்ட். மேடம் இல்ல மேடம் அது क्वेश्चन மோட்ல படிக்கணும் நம்ம. ஆமா படிச்சுட்டே போங்க. நான் வேண்டான்னு பார்த்தேன் क्वेश्चन மோட் வேண்டாம் மேடம், நம்மளே படிச்சுக்கலாம். உள்ளமா படிக்கலன்னா யாரும் மியூட்ல போட மாட்டேன், ரொம்ப டிஸ்டர்பன்ஸா இருக்கு. ஸோ क्वेश्चन மோட் நான் எடுத்துடுறேன், அவாவா படிச்சிடணும். சரியாமா? சரி ஒரு ஸ்லோகம் தானே சொல்லுங்க, எண்ட் பண்ணிடுறேன். ஃபர்ஸ்ட் ஸ்லோகம் நான் படிச்சுட்டேன். ஸ்ரீபதிம் பிரணிபத்யாஹம் ஸ்ரீவத்சாங்கிதவக்ஷசம் श्रीरामोदन्तम् आख्यासे श्रीवाल्मीकि प्रकीर्तितम्. सेकंड श्लोकम्. कृष्णन् सर अल्मेलु सुभाषिनी विद्या कृष्णन् सर. அன்மியூட் பண்ணி வாங்கோமா. அன்மியூட் பண்ணிங்க. நான் ரீட் சார் இருக்காரா? இருக்காரானே தெரியல. ஏன் படிக்க மாட்டேங்கிறாரு? யாரு கடைக்கேசா படிச்சேனே. நான் படிக்கிறேன். கேக்கல கேக்கலையா? திருப்பி படிச்சு. புரா விஸ்வசக புத்ரோ ராவணோ நாம ராட்சசக ஆசீதஸ்யாணிஜோ चातां कुंभकर्ण विभीषणौ चेदु तीव्रेण तपसा प्रत्यक्षीकृत्य वेदसं बव्रिरे च वरान्निष्टान् अस्मादाश्रितवत्सलात्
रावणो मानुषैर्धन्यैः अवत्यत्वं तदानुजः निर्देवत्वेच्छया निद्रां कुम्भकर्णम् अवृणीत च विभीषणो विष्णुभक्तिं वव्रे सत्त्वगुणान्वितः क्षेम्ये तान् वरान् दत्त्वा तत्रैवान् अदत्ते प्रमुखः रावणस्तुतो गत्वा रणे जित्वा जनाधिपं लङ्कापुरीं पुष्पकं च कृत्वा तत्र अवससुखम् यातु दाना सर्वे कातलनिवासिनः दशाननं सप्तस्य लङ्कायां सुखमवसन् मन्दोदरीं मयूसुतां परिणीय दशाननः तस्यां युत्पादयामास मेघनादाः वयं सुतम् रसां रसादलां चैव विच्यसतो रावणः लोकानाक्रमयन् सर्वान् चकारचन् विलासिनिः दूषयन् वैदिकं दुर्जान् अर्थयति स्म सः आत्मजेनो तदो युद्धे वासवं चाप्यपीडयत् तदीयतरुरत्नानि पुनरानाय किङ्करैः स्थापयित्वा तु लङ्कायाम् अवसत्स चिराय सः तदा कर्ण्यसुरैः साकं राक्षसुप्तो ददे सतं पुष्टावचरिकेशं विधाता विविधैः स्तवैः आविर्भूयात् दैत्यारिः प्रपञ्च च पितामहम् किमर्थमागतोऽसि त्वं साहं देवगणैरृति तदो दशाननाद्पीडाम् अजत्सत्तस्मै न्यवेतयत् तच्छ्रुत्वो वाच दादारं हर्षयन् विष्टरश्रवः अलम्बयो नोत्मयोने गच्छ देवगणैः सह अहं दाशरथिर्भूत्वा हनिष्यामि दशाननम् आत्मांशैश्च सुरा सर्वे भूमौ वानररूपिणः जायेरन्मम साहाय्यं कर्तुं रावणनिग्रहे अजीजन ततः शक्रो वालिनं नाम वानरं सुग्रीवमपि माताण्डो हनुमन्तः मारुतः पुरैव जनयामास जाम्बवन्तं च भस्मजः एवमन्ये च विबुधाः कपीन जनयन् बहून् तदो वानरसङ्घानां
वाली प्रवृद्धे अभवत् अमीभिर किलैकी साकं किष्किन्धामुत्युवास च आसीदशरथो नाम सूर्यवंशोदपार्थिवः भार्यास्तित्रो विलब्धोऽसौ चासुलेपेन सन्ततिम् तदसुमन्त्रवचनात् ऋष्यशृङ्खं स भूपतिः आनीय पुत्रकामेष्टिम् आरेभे स पुरोहितः गृहे काकाय संसरम् वेदकाशाय पत्नीस्त्वम् तद्गृहीत्वा तदेवासो पत्नीप्राशदौत्सुकः आचतत्प्राशनादेव निपाद्गर्भम् अधारयन् पूर्णे काले अत कौसल्या सज्जनाम्भोजभास्करम् अजीजनरामचन्द्रम् कैकेयी भरतं तथा ततो சவுண்ட் வந்துட்டே மேடம் விஜயா மாலிங்க ஹெட்போன் போட்டுங்கோமா. ஹெட்போன் போட்டுருக்கேன் மேடம். எல்லாருமே போடுங்க. தெரியல ஏதோ சவுண்ட் என்னோட வருதாமா? வருது. तदो लक्ष्मण शत्रुघ्नो सुमित्रा अजीव जनत सुदै अकारयत् पिता देशां जातकर्मादिकं द्विजैः तदो ववृत्तिरेऽन्योन्यं उक्त्वा सत्त्वादयन्ते सकलासु सविद्यासु पुण्यमभिलेपिरे तद कदाचित् आगत्य विश्वामित्रो महामुनिः ययाचे यज्ञरक्षार्थं रामं शक्तिघरोपमम् गृहीत्वा ततो गच्छन् बलामतिबलां तथा अस्त्राणि च समग्राणि ताभ्याम् उपदिदेशतः गच्छन् सखानुजो रामः कौशिकेन प्रचोदितः ताडकाम् अवदिधीमान् लोकपीडं तत्पराम् तदः सिद्धाश्रमं प्राप्य कौशिकः सह राघवः अध्वरं च समारेभे राक्षसांश्च समागमन्. மேடம் அடுத்தது யாராவது படிங்களே, நான் வரேன். तदोषेन शित्वा मारीचमर्णवे सुबाहु प्रमुखान् हत्वा यज्ञं चापालयन् मुने. कौशिकेन ततो रामो नियमानककान्तः अकल्याशापनिर्मुक्तः जनकेनार्चितो रामः कौशिकेन प्रचोदितः सीतानिमित्तमानीतं धनुषेश्वरम्.
ततो दशरथं दूतैः आनयाय मिथिलाधिपः रामादिभ्यस्तदस्तेभ्यः सीतायाः कन्यका ददौ ततो गुरुनियोगेन कृतो उद्वाह सहानुजः राघवो निर्ययो तेन जनकेन नारुमानितः तदा कर्णयधनुर्भङ्गम् आयान्तं रोषभीषणं विजित्य भार्गवं रामम् अयोध्यां प्राप राघवः तद सर्वजनानन्तं कुर्वान् चेतिदैस्वगैः धामध्यावासुकाकुत्सः सीतया सहितः सुखम् इति श्रीरामोदन्ते बालकाण्डः समाप्तः अदो अयोध्याकाण्डः एतस्मिन्नन्तरे वेगं मातुलस्य युधाजिनः प्रयतो भरतः प्रीतः शत्रुघ्नेन समन्वितः ततः प्रकृतिभिः साकं मन्त्रित्वा च भूपतिः अभिषेकाय रामस्य समारेभे मुदान्वितः कैकेयीतु महीपालं मन्त्राद्भूषिताशया वरद्वयं पुरा दत्तं ययाच सत्यसङ्करम् वनवासाय रामस्य राज्यात्यै भरतस्य च तस्या वरद्वयं कृष्णम् अनुजेन महीपतिः रामं तदैव कैकेयी वनवासाय चादिशत् अनिज्ञप्य गुरून् सर्वान् निर्ययो च वनाय सः दृष्ट्वा तं निर्गतं सीता लक्ष्मणश्चानुजग्मतुः सन्त्यज्ञ स्वगृहान् सर्वे पौराश्चानुययुर्धृतम् वञ्चयेत्वान् पौरान् निष्ठानानिषेधाभवः वाग्ववाक्यमानं सुमत्रेण कथमादियकामत् किञ्जिबेरपुरं गत्वा गङ्गाकुले अथ राघवः गुहेन तत्कृतस्तत्र दिशामे कामुवाच च तारीतं सन्निमन्त्रयासो सीतालक्ष्मणसमन्युतः गुहेना नीतया नावा सन्ततार च याक्वणीम् भरद्वाजमुनिं प्राप्य तं नत्वा तेन सत्कृतः राघवस्य तस्य निर्देशात् चित्रकूटे अवसत् सुखम् अयोध्यां तु ततो गत्वा सुमन्त्रकशोकविह्वलः राज्ञे निवेदयत् सर्वं राघवस्य विशेषितम् तदा कर्म्य समन्त्रोक्तं राजा दुःखविमूढदिः राम रामेति विलपन् देहं त्यक्त्वा दिवं ययौ संरक्ष्य भूपते भूतैरै अनया
मातुलायत भरतस्तुमृतं श्रुत्वा पितरं केकैगिरा संसारादिचकारस्य यथा विदितानुजः अमात्यैश्चोद्यमानोऽपि राज्याय भरतस्तदा वाणायैव यया रामम् आनेतुं नागरैः सह स गत्वा चित्रकूटस्थं रामं शिरजटातरं ययाचे रक्षितुं राज्यं वसिष्ठात्यैर्द्वैजैः सह चतुर्दशा समानीत्वा पुनरास्याम्यहं पुरीम् इत्युक्त्वा पादुके गत्वा तं राम प्रत्ययापयत् गृहीत्वा पादुके तस्मात् वरदो दीनमानसः नन्दिग्रामे स्थितस्थाम्यां ररक्ष च वसुन्धराम् गिरे तस्मात् उषित्वा पुनिशामेकाम् आश्रमे तस्य राघवः विवेश दण्डकारण्यं सीतालक्ष्मणसंयुक्तः श्रीरामोदन्ते अयोध्याकाण्ड समाप्तः। अथ आरण्यकाण्डः व्रजनवनेन काकुत्स्थो विरधां विदिचोदितं सदार अनु विदिचोदितं सदार अनु विराधं विदिचोदितं विराधं विदिचोदितं सदार अनुजम् आत्मानं हरन्तम् अवदितदा स्वरभङ्गाश्रमं प्राप्य स्वर्गितीं तस्य वीक्षय सः प्रदिज्ञे राक्षसानां वधं मुनिभिरर्तिदः तस्मादक्त्वा सुदीक्षणं च प्राणायानेन पूजितः अगस्त्यस्याश्रमं प्राप्य तं ननाम रघोत्तमः रामाय वैष्णवं चापम् ऐन्द्रं तूणीयुगं तथा नामशास्त्र च गङ्गच्च प्रददौ कुम्भसम्भवः जडायुषं वैदेह्याकबालनायेनं पितृवल्लभम् ततः पञ्चवटीं प्राप्य तत्र लक्ष्मणनिर्मितां पर्णशालामध्युवास सीतया सहित सुखम् तत्र अभ्येतैकदा रामं वव्रे शूर्पणखा अपि का तन्निरस्तलक्ष्मणं च वव्रे सोऽपि निराकरोत् राममेव तदो वव्रे कामसन्निभं पुनक्ष विकृता तेन द्रावदृशा लक्ष्मणेन तदा रौषात्
कृतश्रवणनासिका सा तु गत्वा जनस्थानं करायन्न वेदयत् तदा कर्ण्यस्वरकृतो राघवं हन्तुमाययौ दूषणात्रिशिरो मुख्यैः याथुर्धानैः समन्वितः क्षणं लक्ष्मणे सीता निधाय रघुनन्दनः करं स्वाहानुसाङ्गे जपानलौकिकमः तथा शूर्पणखा गत्वा लङ्कामशोकसमन्विता न्यवेदयत् रावणाय वृत्तान्तं सर्वमादितः तच्छ्रुत्वा रावणः सीतां हर्तुं कृतमतिस्तदा मारीच्याश्रमं प्राप्य साहाय्ये तमचोदयत् सो अपि कर्णमृगे भूत्वा सीतायाः प्रमुखे अचरत् सा तु तं मृगमाहर्तुं वार्त्रं समयाचत भर्तारं समयाचत नियुज्य लक्ष्मणं सीतां रक्षितुं रघुनन्दनः अन्वगच्छन् बृहन्तूर्णं स्वरन्तं काननान्तरे विव्यागस मृगं रामः स निजं रूपमास्थितः हासीते लक्ष्मणेत्येवं रुदन् प्राणान् समत्यजत् लक्ष्मणचोदितोदृशं तथा प्राप्य प्रययौ राघवान्विहम् तदन्तरे समासाद्य रावणो यतिरूपधृत् सीतां गृहीत्वा प्रययौ गगनेन मुदान्वितः तदो जडायु आलोक्य यमानं तु जानकीं प्राग्रस्तु रावणं प्राप्य तुण्डभक्षणखैर्भृशम् चित्वैनं चन्द्रहासेन पादयित्वा च भूतले गृहीत्वा रावणः सीतां प्रविशान् निजमन्दिरम् अशोकवनिकां मध्ये संस्थाप्य जनकात्मजां रावणो रक्षितुं चैनं नियोज्य निशाचरैः மேம் எனக்கு கேஸ் வந்துட்டு நான் வாங்கி வச்சுட்டு வரேன் மேம் சரி दृष्ट्वा तत्र वैदेही विचिन्वानो वनान्तरे सहानुजो गजराजं छिन्नपक्षं ददर्श सः तेनोक्तां जानकी वार्तां श्रुत्वा पश्चान्मृतं च तं दत्त्वा सहानुजो रामः चक्रे तस्योदक्रियाम् आत्मजोने अभिभवं पक्षात्
कुर्वीतीं पति लक्ष्मणः अयोमुखीं सखाराक्षु कृच्छ्रवण नासिकाम् गृहीतो तौ कबन्तेन भुजो तस्य नयकृतताम् ततस्तु याचितो तेन तत्तेऽहं देहतृक्षताम् दिव्याकृते रामुंस्ये त्वामुपलभ्यते सुप्रेव विषयभूखस्तं यायुक्त्वा शिवं जयौ तथा प्रीतो रघुश्रेष्ठः शबस्याश्रमाभ्यया तया विपूजिता पश्चात् इति श्रीरामोदन्ते आरण्यकाण्ड समाप्तः। अथ किष्किन्धाकाण्डः हनुमान् अथ सुग्रीव निर्देष्टो रामलक्ष्मणो प्राप्य श्रुत्वा तु वृत्तान्तं तेन तौ समयोजयत् ततो रामस्य वृत्तान्तं सुग्रीवाय निवेद्य सः सख्यं च कारयामास तयोः पावः सन्निधौ प्रतिज्ञे तदा रामो हनिष्यामीति वालिनं तदस्यामि वैदेह्यम् इत्यनेन च संस्कृतम् सुग्रीवेण अथ रामाय उभयस्य कारणं निवेदयति अशेषं च तदाद्यधिकं च तस्य दर्शनं दुन्दुभेकायं सुग्रीवेण प्रदर्शितं सुदूरं प्रेषयामास पुष्टेन राघवः पुनश्च दर्शितांस्तेन शालान् सप्त रघुत्तमः बाणेनैकेन चिच्चेत् सार्धं तस्य अनुसङ्ख्यया किष्किन्धां प्राप्य सुग्रीवः ततो राम समन्वितः जहर्जातीव संहृष्टः कोपयन् वानरातिपम् वाले निष्क्रम्य सुग्रीवं समरे अपीडयद्वृशं सोऽभिसङ्गं सम्बङ्गः सर्वाङ्गं भ्रातृधृत्वा सिंहम् पुनरेव च वालिनं प्रणायभयचित्तं तस्यैकामस्तिरोचितः हेममालिततो बाली तारया अभिहितं हितं निरस्य कुपितो भ्राता रणं चक्रे सुदारुणम् बाणेन वालिनं रामो विद्वा भूमो नयपादयत् सोऽपि राम इति ज्ञात्वा देहं त्यक्त्वा दिवां ययो पश्चात्तबन्धं सुग्रीवं समाश्वास्य रघुत्तमः वानरामधिपतिं सकाराक्षि तपश्शलः तदो माल्यवतः पृष्टे रामो लक्ष्मणसंयुतः उवाच चतुरो मासान्
सीता विरहदुःखितः रामस्य निर्देश लक्ष्मणो वानराधिपम् आनय सुलभैः साक्षां स्वमुमां प्रमुखैः सुग्रीवो राघवं दृष्ट्वा वचना तस्य वानरान् नययुङ्ग सीतामन्वेष्टुम् आशाशु स्वपवपि सदसृष्वपि ओके ततो हनुमतः बाणो ददो रामो अङ्गुलीयकं विश्वासाय तु वेदैः तद्गृहीत्या च निर्ययो ततो हनुमत्प्रमुखा वानरा दक्षिणां दिशं गत्वा सीताम् अचिन्वन्तः पर्वतं विन्दयाप्नुवन् समयादिक्रमात् तत्र शत्रुः प्रयोपवेशनं तत्र प्रायोपवेशनं ते अत्र संवादिना प्रोक्तां सीता वार्तां च शुश्रूः ततः प्राप्नुवन्तम् अङ्गदाभ्यासप्लवङ्कमांस संविलङ्कयितुं तेषां न कक्षित्वत् अभवत् समः स्वप्रभाव प्रशंसाभिः तदा जाम्बवद्दुक्तिभिः संवर्धिनो महेन्द्रात्रिम् आरोहानिलात्मजः श्रीरामोदन्ते किष्किन्धाकाण्डः समाप्तः अभिवादसकलान् अमरान् भवनात्मजः गुग्गुलवेषे निरे तस्मात् विलम्बयितु अर्णवम् ஒரு நிமிஷம் ஹலோ போட்டோ எடுத்துருக்கேன் ஒரு நிமிஷம் ஹலோ सुन्दरकाण्डः अभिवाद्याथ सकलान् अमरान् पवनात्मजः पुप्लुवे च गिरे तस्मात् विलङ्घयितुमर्णवम् स समुल्लङ्घय मैनाकं सुरसम् अभिवाद्य च निहत्य सिंहिं कां नीत्या पारं प्राप महोददेहे लङ्कादिदेवतां जित्वा तां प्रविश्य अनिलात्मजः सीतां विचिन्वननत्राक्षित् निद्रानं निशिरावनम् अवश्यं तत्र वैदेहीं विचिन्वां सदस्ततः अशोकवनिकां गत्वा सीतां खिन्नां तदक्षसः पादपं कंसितारुह्य तत्फलाशैः सुसंवृतः आस्थे स्म मारुतिस्तत्र सीतेयम् इति तर्कयन् मैदेव्यं मदनापितः भार्या भवमेत्येवं बहुधा समयाचत अहं त्वदनुगाना स्याम् इत्येषां तं निराकरोत् काममन्युपरीतस्मा
रावणोऽथ गृहं ययो गते तु रावणे सीतां प्रलपन्तीं च मारुतिः उक्त्वा रामस्य वृत्तान्तं प्रददौ चाङ्गुलीयकम् तत्समादाय वैदेही विलप्य च पृशं पुनः चूडामणिं तदो तस्य करे सा मारुदेहि प्रियम् मा विषादं कृता देवी राघवो रावणं रणे हत्वा त्वं निश्यतीत्येनाम् आश्वास्य सविनेर्ययौ निधिमान् सोऽभिसञ्चिन्त्य बभत्सो उपवनं च दत् आक्षादीनि च रक्षांसि बहूनि समरे अवदीत् युक्ते बन्धः भवनन्दनः तदा बन्धुनाथस्य रावणाय निवेदयत् रक्ष्यो दीपितलाङ्गुलः सतुलङ्कामशेषतः दग्ध्वा सागरमुत्तीर्य वानरान् समुपागमत् सा गत्वा वानरैः साकं राघवायात्मना कृतं निवेदयित्वा सकलं ददौ चूडामणिं च तम् इति श्रीरामोद्धन्ते सुन्दरकाण्डः समाप्तः। अथ युक्तकाण्डः अथ असङ्ख्यैः कविगणैः सुग्रीवप्रमुखैः सह निर्ययो राघवस्तूनां तीरं प्राप महोदधेः तदा विभीषणो प्रात्र रामम् उपागमत् लङ्काधिपत्य अभ्यषिञ्चेत् एनं रामो अरिमर्दनः उक्तमार्गसमुद्रेण तत्र सेतुं नलेन सह कारयित्वा तेन गत्वा सुवेलं प्राप पर्वतम् रावणस्य नियोगेन निर्गतान् युधिराक्षसान् सहस्रप्रमुखान् हत्वा नेतुस्ते सिंहविक्रमाः सुग्रीवश्च हनुमांश्च तदा राघवलक्ष्मणो राक्षसान् सुबुहून् युद्धे जग्नुर्भीमपराक्रमाः रावणिस्तु तदो अप्येत्य समरे रामलक्ष्मणौ ननाह नागपाशेन नागारिस्तौ व्यमोचयत् रावणोऽपि तदो युद्धे राघवेन पराजितः कुम्भकर्णं प्रबोध्याशु रामं हन्तुं न्ययुग च रावणो अपि तदो युद्धे राघवेन पराजितः कुम्भकर्णं प्रबोध्याशु रामं हन्तुं नियुक्त च ततो वानरसङ्कान्त भक्षयन्तं निशाचरं येत्रेण तेन रामेदि निजकान्तरे दिशाम् ततो रावणसन्दिष्टो देवान्तकनरान्तकौ हनुमद् अङ्गदाभ्यां तु निहतो रणमूर्धनि अथादिकायम् आयान्तं रथमारुह्य वाहिनीं
अर्थयन्तं महाकायं लक्ष्मणस्य अवधिक्षरैः तदो रावणसंतिष्टः सक्रजित् राघवौरणे ब्रह्मास्त्रेण च दौ बद्ध्वा वानरांश्च अवदीक्षरैः रजाम्पवतो वाक्यात् गत्वा सौषातिपर्वतं मारुतिः औषधिस्तत्र दृष्ट्वा कोपं सहारसः भृगरं तं समुत्पाट्य गृहीत्वा पुनरागतः दासां गन्थेन वै सर्वान् राघवादीन जीवयत् अथादयन्तो तत्सैन्यं वीक्ष्यतौ बलशालिनौ कुम्भं रामो अवधीद्वानैः कुम्भं चात्मजो रवे ततः करात्मजं तेन रावणेन प्रचोदितम् पीडयन्तं कपीनबाणैः जहान अस्त्रेण राघवः तदः संदप्तहृदयो रावणो युद्धदुर्मदं प्रचोदयामास सूदं युद्धे हन्तुं च राघवौ नगरानिर्ययो तूर्णम् इन्द्रजित् समितिं च यः माया सीतां विनिक्षिप्य निर्वेशमोहनाय वै वानरेष्वपि पश्यत्सु हनुमत्प्रमुखेषु च जगान् सीतां कङ्केन शितेन समिदिञ्जयः उपगम्य ब्रवीत् रामं हनुमानिखिलं तदा श्रुत्वा वृत्तान्तमखिलं रामो मोहम् अवापत विभीषणो अथ सम्प्राप्य दृष्ट्वा रामं च मूर्छितं विषण्णात् वानरान् वाचा सान्त्वयन् निधिम् अब्रवीत् मिथ्या विषादं संयत्य जगन्नायक हे प्रभो शृणु मोहमिहिदं वाक्यं ज्ञात्वा रावणिमानसम् दुरात्मना कृता माया राक्षसेन्द्रसुदेन वै विजृम्भिलायां लोकं कर्तुं तेन दुला किल लक्ष्मणं प्रेषयादैव मया सह समन्त्रिणा कृते होमि तत्र रिपुः अजेयो भवति ध्रुवम् रामः सौमित्रे राक्षसेन्द्रसुतं जहि शीघ्रं रावणस्य अनुजेन सह लक्ष्मणस्तु तदा रामं
आमन्त्रत विभीषणः त्रिकुम्भिनां प्रापतोऽर्णम् इन्द्रजित् यत्र वर्तते अदर्शयत् भातृपुत्रं धर्मात्मा स विभीषणः लक्ष्मणो भेदयामास राक्षसाञ्चर सञ्चैः कृत्वा शिरं तत्र युक्तं येन्द्रेण अस्त्रेण वै स्पृशा शिरसिच्छेद सैमित्रिः दशानन सुदस्य हि सुदस्य वदं श्रुत्वा रावणाशोकगर्जितः नष्टधैर्यो विह्वलाको विललापकुलेन्द्रियः निरर्धकं तु जन्म जल्पितं च निरर्थकं येनाहमद्य पश्यामि अदबिन्द्रजितं रणे मानुषेण संज्ञायाद्व्यास्तेन दीनेन त्यक्त्वा मां पुत्रजीवितम् इन्द्रं जित्वा तु तं बद्ध्वा लङ्कामालिय वैबलात् अकरोत्वं प्रतापेन कारागृहनिवासिनम् मोचयामास ब्रह्मा त्वां सात्वयित्वा अमरादिबं दादृत्वं कुत्र मां त्यक्त्वा कदोत्य सुतुरासदः किं करिष्याम्यहं पुत्र कव गच्छामि वदा गुणा नय मां पुत्र हन्तासि तत्र तेन विलम्पवनम् लोकेषु त्वत्समो नास्ति तादृशस्य पिताम् अस्म्यहम् इत्याशया स्थितं पुत्र गर्वितेन मयात्र हि गुम्राशो प्रजद्रंष्ट्वश्च कुम्भकर्णक प्रतापवान् राक्षसा निहताः सर्वे प्रगस्त प्रमुखा अपि इत्येवं बहुधा तत्र विलप्य स तु रावणः अन्तर्नियम्य दुःखानि कोपं चक्रे सुदारुणम् रथं सूत ममाग्ने त्वं क्षिप्रं कुरु जैषिणः रामं लक्ष्मणं हन्तुं निर्गमिष्याम्यहं गृहात् इत्युक्त्वा रथमारुह्य शीघ्रं सारथिवाहितं रामेण सह संगम्य युद्धं चक्रे सुदारुणम् ततो मातलिनानितं रथमैन्द्रं समारुहन् रराज रामो धर्मात्मा विद्युक्तो यद रविः चकार युद्धं सुमूलं देववृन्दे च पश्यति सीताहरण कोपात् रामो धर्मभृताम्बरः
रावणं लोकसङ्कटं जगानरामवेदान् ब्रह्मोदस्तेन संभृणे मन्दोदरीं वदं श्रुत्वा भर्तुर्यतरस्तथा विललापरणं गत्वा सुररीव भिषातुरा विभीषणो अथ रामेण सन्तिष्टः सह राक्षसैः चकार दहनं तस्य रावणस्य गतायुषः हता अग्निवचनात् सीतां रामो वीक्षय सुनिर्मलां सन्दिष्टो देववृन्दैक्ष जग्राह पितृसन्निधौ तदैव युद्धं कर्मैतत् सर्वलोकभयङ्करं सत्त्वैदेक्या सकृते राम सा तु लक्ष्मीर्भवान् स्वभुः इत्येवं देवसंशयश्च मुनिविश्वासविभूजितः लक्ष्मणश्च तुदोषात् रामो विश्वासमाययौ विभीषणस्य धर्मात्मा सत्यसन्धपुरापदिगे नारयमासन्ने श्रीवान् अमृते अभिषेचनम् எத்தனாவது அது 52 சொல்லணும் குருஜி நீங்க 52 சொல்லணும் ஓகே ततः पुष्पकमारुह्य அது படிக்கணும் ततः पुष्पकमारुह्य मित्रे जगत्पतिः भार्यानुजाभ्यां सहितः किष्किन्धां प्राप राघवः किष्किन्धाम् अनिलयाः सर्वा कपीनां योषितः प्रियाः सीता कुतूहलात् पुष्पं विमानं ताः समारुहन् अथ दाशरथीः श्रीमान् भरतं दृष्टमिश्रया भरद्वाजाश्रमं प्राप्तः तत्र तेन निवारितिः भरतस्यान्तिकं रामः प्रेषयामास मारुतिं रामस्य दर्शनात् अग्निप्रवेशं काङ्क्षतो भृशम् तत्र तेन मुनीन्द्रेण सानुजगसुहृद्घनः सन्तोषविवशोनात् रामोऽपि विधिभूजितः अयोध्यां प्रविशतोऽयम् अभिनन्दितः अयोध्यानिवासास्ते जनाः सर्वेऽपि तोषिताः अभिगम्य ब्रुवं रामं धन्याः वयमिति धृतम् चातकास्तु घनान् दृष्ट्वा मयूराश्च यथा शिशून् आसाद्य मातरिस्तोषं तदा प्रापुर्जना भुवि अथा अभिषेकं रामस्य विशिष्टात्या
मुदान्विताः सहिता मन्त्रिभिक्षकुः वसवो वासं यदा यथा अभिषेकोत्सवे सर्वे सुग्रीवाद्याः कवीश्वराः हेयार्थं पूजितास्तासन् त्रयकन्दम् अभ्रभूषणैः विशिष्य मुक्ताहारेण सीतया हनुमान् मुदम् भूजयतश्च तदा लेभे यथा सीतावलोकने सर्वसावानरेणां च कौसल्यापुत्रवत्सला भूषयामास भक्तचन्द्रनकुमैते रामाज्ञा सर्वे अपि सुग्रीवादि प्लवङ्गमाः किष्किन्धाम्रे वीरे कृच्छा श्रीरामो सह आसुराः अति भोक्तो दीर्घजीवी लङ्कां समरसाधकः अनुज्ञातः स रामेण लङ्कां प्रायात् विभीषणः पिदुस्ति सह पितुसिंहासनं प्राप्य भ्रातृभिः सहितोत् अनतः विरराज तदा रामो यथा विष्णु त्रिविष्टवे लक्ष्मणा अनुमते रामो युवराज्यं सुदत्तवान् परदाय प्रमेयाय प्राणात् प्रियतराय सः चत्वारस्ते महात्मानः सबर्ह्या लघुसत्तमाः स्वे सधारे यथा चन्द्रः तदा रेजुगुस्वपत्तने इति श्रीरामोदन्ते युद्धकाण्डः समाप्तः। राजा प्रत्यागृहे वाल्मीकिः आनीयेनां निजाश्रमम् अन्तःपत्नीं समाश्वास्य तत्रैव वासयत्सुखम्। ऋषिभिः प्रार्थितस्यात् राघवस्य नियोगतः शत्रुघ्नो लवणं युद्धे निहत्यैनानपालयत्। रामो हेममयीं पत्नीं कृत्वा यज्ञं विदन्वति आनीय ससूतां सीतां तस्मै प्रचोदसोतदौ। शङ्क्यमाना पुनश्चैवं रामेण जनकात्मजा भूम्या प्राक्षितया दत्तं विवरं प्रविशेष। अत रामस्य निर्देशात् पौरैः सगवनौकसः निभञ्जय सरयुतीर्थे देहं त्यक्त्वा दिवं ययुः।
ततो भरतशत्रुघ्नौ निसम्भूव समापदुः रामो वेमांशं वेदं तत्साधामाविशस्तनम् श्रीरामो दन्तम् आख्यातम् इदं मन्दधिया मया समीक्ष्य निपुणे सद्भिः संशोध्य परिगृह्यताम् यस्तु दासरथिर्भूत्वा रणे हत्वा च रावणं ररक्ष लोकान् वैकुण्ठः रक्षतु चिन्मयः इति श्रीरामोदन्ते उत्तरकाण्डः समाप्तः इति श्रीरामोदन्तं समाप्तम्। राम राम थैंक यू राम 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 ते गुरुजी नमस्ते। मार्गेण शुभमस्तु नित्यं लोका समस्ता सुखिनो भवन्तु धन्यवादः गुरुजी। हरि ओम। थैंक यू मैडम। धन्यवाद। जय श्री राम गुरुजी। श्रीराम। जय श्री राम। जय श्री राम। जय श्री जय श्री